ॐ मङ्गलं देशिकेन्द्राय यमिनां चक्रवर्तिने पराशक्तिस्वरूपिण्यै देव्यै मात्रे च मङ्गलम् सत्यसन्धस्य भक्तस्य सुधीरामस्य सूनवे गदाधराय मेदिन्यामवतीर्णाय मङ्गलम् गदाधरसुनाम्ने च भक्त्या वेष्टितचेतसे अनादृतान्यविद्याय मङ्गलम् ब्रह्मचारिणे भवतारणदक्षाया सन्निधौ दक्षिणेश्वरे अपूर्वकालिका पूजा निरतायास्तु मङ्गलम् मधुरानाथ विश्वास सेवा निर्वृत चेतसे तपश्चरणशीलाया योगीसायास्तु मङ्गलम् साधकव्याज सन्दिष्ट सर्वाम्नाय सुवत्मने सर्वतन्त्रस्वतन्त्राय नित्यसिद्धाय मङ्गलम् तपसि ब्रह्मचर्ये च या स्वस्य सहधर्मिणि तस्या श्रीशारदा देव्या भर्त्रे भवतु मङ्गलम् तोतापुरीयतिप्राप्तचरमाश्रमहेतुके समाधौ निर्विकल्पाख्ये सुदीर्घस्थाय मङ्गलम् स्थिताय मातुरादेशाज्जगदुद्धारकारणात् पूर्णाहन्ता स्थितौ भावमुखे भवतु मङ्गलम् पश्यते मातरं स्त्रीषु मृत्पिण्डं काञ्चनं तदा सर्वभूतेषु च ब्रह्मा मायातीताय मङ्गलम् सदारो अपि विरक्तानां यतीनां पुरतस्तु यः सदाशिवस्वरूपाय तस्मै भवतु मङ्गलम् ब्रह्मानन्दादिसच्चिस्य गणपूज्यपदायते ते शुद्दीप्तात्मबोधाय परमहंसाय मङ्गलम् गर्जद्वेदान्तसिंहेन विवेकानन्दरूपिणा अपास्तनिद्राभूतेन कारितास्मै च मङ्गलम् संसारसागरोत्तारसेतुभूताङ्घ्रिरेणवे गुरवे सर्वलोकानां रामकृष्णाय मङ्गलम् ॐ स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय मङ्गलम् मङ्गलम् गुरुदेवाय देव्यै मात्रे च मङ्गलम् मङ्गलम् भक्तवृन्देभ्य सर्वलोकाय मङ्गलम् मङ्गलम् भक्तवृन्देभ्य सर्वलोकाय मङ्गलम्।